व्याख्या मुद्रां करसरसिजय पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशविप्लावयन्मान् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य चतुर्थाध्यायस्य तृतीयपादस्य व्याख्यानं चलति। अद्य अधिकृत्य कृते ग्रन्थे शिशुक्रन्दयमसभद्वन्द्वेन्द्रजननादिभ्यश्च सोऽस्य निवासः अभिजनश्च वासुदेवार्जुनाभ्यां बुन् जनपदीनां जनपदवत् सर्वं जनपदेन समानशब्दानां बहुवचने एतेषु सूत्रेषु व्याख्यानं भवति। पूर्वं काशिकादृष्ट्या अनन्तरं भाष्यदृष्ट्या व्याख्यानं करणीयमस्ति। अधिकृत्य कृते ग्रन्थे इति सूत्रे तद्गच्छति पथि दूतयोः इत्यस्मात् सूत्रात् तत् इत्यस्य अनुवृत्तिर्भवति। तेन अत्र तत् इति द्वितीयान्तं पदम्, तेन द्वितीयान्तात् यन्तात् आवन्तात् प्रातिपदिकात् अधिकृत्य कृते ग्रन्थे इत्येतस्मिन् अर्थे प्रत्ययः भवति। अत्र केवलम् अयं प्रत्ययः भवति इति निलोकितः। अतएव यथा विहितं प्रत्ययो भवति, अर्थात् सामान्य प्रत्ययोऽपि भवति अथवा यत्किञ्चित् सूत्रं प्रकृतिविशेषात् तत् प्रत्ययविशेषं शास्ति तदपि भवति इत्यर्थः। यथा विहितं प्रत्ययो भवति इत्यस्य तात्पर्यम्। यत् तत्कृतं ग्रन्थश्चेत् तत्कृतं ग्रन्थः भवेत् इति विषयेपि चिन्तनीयमस्ति। यथा सुभद्राम् अधिकृत्य कृतः ग्रन्थः सौभद्रः, अत्र सुभद्रशब्दात् अणप्रत्ययः अनेन सूत्रेण तन सौभद्रः भवति। गौरीमित्रः एवं गौरीमित्रः इत्यपि वर्तते। तत्र गौरीमित्र तत्रापि अत्र एवं यायातः इत्यत्र अत्रापि अणप्रत्ययः अधिकृत्य ग्रन्थे अर्थे अत्र संजातः वर्तते। ग्रन्थै इति कथम् उक्तं वर्तते, अर्थात् तत्र अधिकृत्य तत्र कश्चन कार्यविशेषः कृतः किन्तु सः ग्रन्थः नास्ति, कश्चन अन्यः वर्तते। तद्विषये अनेन सूत्रेण कार्यं न भवति। यथा सुभद्राम् अधिकृत्य कृतः प्रासादः इत्यर्थे अत्र न भवति। लुवाख्यायिकार्थस्य प्रत्ययस्य बहुलं लुक्, अर्थात यत् आख्यायिकार्थः यः प्रत्ययः, अर्थात यथा सुभद्राम् अधिकृत्य कृता आख्यायिका काचन भवति तर्हि तस्य लुक् भवति तस्य प्रत्ययस्य इति एतस्य वार्तिकस्य तात्पर्यम्। लुवाख्यायिकार्थस्य प्रत्ययस्य बहुलं वासवदत्ताम् अधिकृत्य कृता आख्यायिका वासवदत्ता। एवमेव कादम्बरी इति शब्दोऽपि तथैव वर्तते। कादम्बरीम् अधिकृत्य कृता आख्यायिका कादम्बरी इत्येव भवति। तस्मात् विहितः यः प्रत्ययः अणप्रत्ययः तस्य लुक् भवति। एवं सुमनोत्तर शब्दः वर्तते। सुमनोत्तराम् अधिकृत्य कृता आख्यायिका सुमनोत्तरा उर्वशी। अत्र भैमरथी इति न भवति। भैमरथीम् अधिकृत्य कृतः भीमरथम अधिकृत्य कृता आख्यायिका
भीमरथी इति न भवति भैमरथी अत्र अर्थात् तत्र लुक् न भवति इत्यादि। एवं एतस्य विषये अत्र विचारः जातः काशिका दृष्ट्या। भाष्यकार अधिकृत्य कृते ग्रंथे इति सूत्रे कथयति अधिकृत्य कृते ग्रंथे लुप् आख्यायिकाभ्यः बहुलम् आख्यायिकाभ्यः विषये अत्र लुप् भवति। यदा अत्र वासव दत्ता सुमनोत्रा इति पदद्वयम् अत्रापि दत्तं वर्तते, न च भवति भैमरथी इत्यत्रापि एतत् उदाहरणम् अत्रापि दत्तं वर्तते, अर्थात् कुत्रापि न भवति इत्यर्थः अनेन ज्ञायते। अग्रे तावत् सूत्रं वर्तते अधिकृत्य कृते ग्रन्थे इत्यधिकारे एव इति विषये एव शिशु क्रन्द यम सभ द्वन्द्वेन्द्र जननादिभ्यश्च इति सूत्रं कथयति यत् द्वितीयान्तात् यन्तादावन्तात् प्रातिपदिकात् अधिकृत्य कृते ग्रन्थे इत्यर्थे शिशु क्रन्द यम सभ एवं अत्र द्वन्द्व समस्तः यः शब्दः एवं इंद्रजननादिगण पठितेभ्यः शब्देभ्यः छ प्रत्ययः भवति। यथा अत्र प्रयोगः वर्तते शिशूनां क्रन्दनम् इशिशु क्रन्दः शिशूनां क्रन्दनम् इति शिशु क्रन्दः अत्र षष्ठी समासः। शिशु क्रन्दम् अधिकृत्य कृता ग्रन्थः अत्र यद्यपि अधिकृत्य कृते ग्रन्थे इति सूत्रेण अणप्रत्ययस्य प्राप्तिरस्ति किन्तु तम् अणप्रत्ययं प्रबाध्य अत्र अनेन सूत्रेण छ प्रत्ययः भवति, तेन शिशुक्रन्दीयः इति भवति। एवं यमस्य सभा यमसभा यमसभाम् अधिकृत्य कृतः ग्रन्थः इति विग्रहे अत्र यमसभ इत्यस्मात् अत्र छ प्रत्यय कृते यमसभीयः इति भवति। एवं द्वन्द्वः द्वन्द्वसमस्तः शब्दः यदा अग्निकाश्यपः अग्निश्च काश्यपश्च इति अग्निकाश्यपौ अधिकृत्य कृतः ग्रन्थः अग्निकाश्यपीयः। एवमेव तत्र शेनकपोतीयः शेनश्च कपोतश्च इति शेनकपोतौ तौ अधिकृत्य कृतः ग्रन्थः शेनकपोतीयः। अत्र द्वन्द्वसमासः वर्तते। एवमेव शब्दार्थश्च सम्बन्धश्च इति शब्दार्थसम्बन्धौ तौ अधिकृत्य कृतः ग्रन्थः कृतं प्रकरणं शब्दार्थसम्बन्धीयं प्रकरणम्। एवमेव अत्र वाक्यं च पदं च इति वाक्यपदे अधिकृत्य कृतः ग्रन्थः कृतं पुस्तकं वाक्यपदीयम्। एवं इंद्रजननादिगण पठितेभ्यः शब्देभ्यः यथा इंद्रजननम् अधिकृत्य इंद्रजननीयम् प्रद्युम्नागमनम् अधिकृत्य कृतं पुस्तकं प्रद्युम्नागमनीयम्। इंद्रजननादिः आकृतिगणः तेन यादृशा एवं भूतः कश्चन प्रयोगः वर्तते तर्हि तेन प्रयोगेण तस्य पाठः अत्र अनुमेतव्यः। अतएव अत्र प्रयोगतः अनुसर्तव्यः। प्रातिपदिकेषु न पठ्यते, प्रातिपदिकेषु तस्य पाठः नास्ति। अग्रे तावत् वार्तिकम् अस्ति द्वन्द्वे देवासुरादिभ्यः प्रतिषेधः। द्वन्द्वविषये देवासुर रक्षोसुर गुणमुख्य एते प्रयोगाः अत्र न गृह्यन्ते। देवासुरादिगण पठिताः ये शब्दाः ते द्वन्द्वेषु न गण्यन्ते। तेन देवासुरम् अधिकृत्य कृतं पुस्तकं दैवासुरं रक्षोसुर देवासुरौ अधिकृत्य कृतं पुस्तकं दैवासुरं रक्षश्च असुरश्च रक्षोसुरौ तौ अधिकृत्य कृतं पुस्तकं राक्षोसुरम्। एवमेव गुणश्च मुख्यश्च इति गुणमुख्ये अधिकृत्य कृतं पुस्तकं गौडमुख्यम्।
एवं अत्र वर्तते इन्द्रजननादे आकृतिगणत्वात् शिशुक्रन्दादयोऽपि तत्रैव द्रष्टव्याः अतः तत्र यतोहि शिशुक्रन्दादयः ये सन्ति तत्रैव एतेषामपि आकृतिगणत्वात् इन्द्रजननादयः आकृतिगणाः सन्ति शिशुक्रन्दानामपि तत्रैव पाठः स्वीकरणीयः इति ग्रन्थकारस्य आशयः प्रपञ्चार्थम् येषां पृथक्तया ग्रहणं वर्तते एवं च सति देवासुर प्रतिषेधो न वक्तव्यः देवासुरादिभ्यः तत्र प्रतिषेधः न वक्तव्यः छ प्रत्ययस्य यतोहि ततः छ प्रत्ययस्य अदर्शनात् तच्छ प्रत्ययः दृश्यते एव न एवं च सति देवासुरादि प्रतिषेधो न वक्तव्यः देवासुराभ्यः तत्र छ प्रत्ययस्य प्रतिषेधः भवति प्रतिषेधकथनस्य आवश्यकता नास्ति छ प्रत्ययस्य अदर्शनात् तत्र अथवा एवं देवासुरा द्वन्द्वे देवासुरादिभ्यः प्रतिषेधः वक्तव्यः एवं से देवासुरादि प्रतिषेधो न वक्तव्यः ततश्च प्रत्ययस्य अदर्शनात् इत्यस्य कथनस्य अत्र न इति न करणीयम् अत्र तथा एवं च देवासुर प्रतिषेधो वक्तव्यः इति भवेत् नाम ततश्च प्रत्ययस्य अदर्शनात् अतः तत्र एवं अथवा एतस्य व्याख्या एवं करणीया यत् प्राप्तौ सत्यां निषेधः अतः छ प्रत्ययस्य प्राप्तिरेव नास्ति कथमिति चेत् अनभिधानात् अस्मात् हेतोः अत्र प्रतिषेधोऽपि न वक्तव्यः इति मन्ये ग्रन्थकारस्य आशयः तावत् भाष्यग्रन्थं पश्यामः एतस्मिन् विषये भाष्यकारः अधिकं न वक्ति सः कथयति द्वन्द्वे देवासुरादिभ्यो प्रतिषेधः इति वक्ति द्वन्द्वे देवासुरादिभ्यः प्रतिषेधो वक्तव्यः दैवासुरं राक्षोसुरं दैवासुरी राक्षोसुरी तो एवं रूपेण एतस्य तात्पर्यम् अत्र केवलम् एतदेव वार्तिकम् अत्र भाष्ये विचारितं वर्तते अतः अत्र काशिकाकारस्य यत् कथनं वर्तते देवासुरादिभ्यः प्रतिषेधो न वक्तव्यः इति तत्र विचारणीयः सः ग्रन्थः काशिकाकारस्य यतोहि अत्र वार्तिककारः यथैव वक्ति तथैव भाष्यकारः अपि तस्य समर्थनं विदधाति इति कृत्वा अत्र देवासुरादिभ्यः छ प्रत्ययः न भवति इति प्रतिषेधः वक्तव्य एव इत्येवं ज्ञातव्यम् अग्रे तावत् वार्तिकं सूत्रमस्ति सोऽस्य निवासः अभिजनस्य इति सूत्रद्वयं सहैव पठितं वर्तते भाष्ये अतः अनयोः व्याख्यानं सहैव वर्तते किन्तु काशिका ग्रन्थे अनयोः व्याख्यानं पृथक्तया वर्तते तथा पृथक्तया अस्माभिः पूर्वं सूत्रद्वय विषये तत्र काशिका ग्रन्थं पश्यामः सः अस्य निवासः सः इति प्रथमान्तं पदं द्योतयति तेन स प्रथमासमर्थात् अस्य निवासः इति अर्थे अस्य इति षष्ठ्यर्थे यथा विहितः प्रत्ययः भवति तो यत् प्रथमासमर्थं निवासश्चेत् स भवति अर्थात् प्रथमान्तात् यन्तात् प्रातिपदिकात् यन्तात् आवन्तात् प्रातिपदिकात् अस्य निवासः इत्यर्थे यथा विहितः प्रत्ययः यथा विहितं प्रत्ययो भवति निवास इति शब्दस्य अर्थः निवसन्ति अस्मिन् इति निवासः निवासस्थानम् इत्यर्थः निवासः इत्युक्ते निवासस्थानं देशः उच्यते तो सृग्नो निवासः अस्य मथुरा निवासः यस्य राष्ट्रं निवासः यस्य एवं भूते विग्रहे एतेभ्यः सृग्न मथुरा राष्ट्रशब्देभ्यः अत्र अण् प्रत्यय कृते सति सृग्नः माथुरः राष्ट्रियः अत्र राष्ट्र इति शब्दात् घ प्रत्ययः भवति तो राष्ट्रियः इति शब्दाः अत्र सिद्ध्यन्ते एवं अभिजनस्य इत्येतत् सूत्रं यद् वर्तते तत्रापि सः अस्य इत्यस्य अनुवृत्तिर्भवति सोऽस्य निवासः इत्यस्मात् सूत्रात् तेन प्रथमान्तात् यन्तात् आवन्तात् प्रातिपदिकात् अस्य अभिजनः इति विग्रहे अत्र यथा विहितं प्रत्ययः भवति अस्य इति षष्ठ्यर्थे यथा विहितं प्रत्ययो भवति इत्यत्र तात्पर्यं वर्तते यदि प्रथमा समर्थः अभिजनश्चेत् सः तत्र प्रश्नः भवति अभिजन इति शब्दः निवास इति शब्दः उभयोः तत्र निवासवाचकत्वमेव वर्तते तर्हि पृथक्तया अनेः विधान तत्र उपदेशस्य का आवश्यकता इति प्रश्नः उदेति
अत्रोच्यते तत्संबंधात् देशः अभिजनः इत्युच्यते। अभिजनः नाम पूर्वबान्धवः यत्र निवसन्ति। पूर्वबान्धवः अत्र तत्र पूर्वबान्धवः इत्युक्ते भवताम् अत्र निवासः तत्र मन्ये तत्र त्रिपुरुषाः चत्वारो अपुरुषाः अत्र निवासं कृतवन्तः सन्ति। इतः पूर्वं ये तत्र अस्माकं पूर्वजाः अन्यत्र आसन् स देशः अभिजन इत्युच्यते। यत्र पूर्वजानां पूर्वं निवासः आसीत् सः देशः अभिजनः उच्यते। यत्र साम्प्रतं निवासः क्रियते स देशः निवासशब्देन कथ्यते। अतएव अत्र काशिककारो विभक्ति अभिजनः पूर्वबान्धवः तत्संबन्धात् देशः अभिजन इत्युच्यते। सदा अभिजन इति शब्दः पूर्वबन्धुवाची वर्तते। यस्मिन् पूर्वबान्धवस्य निवासः वर्तते स देशः अभिचारात् तत्र सोऽपि अभिजनः उच्यते। तस्मात् यः देशवाचिनः प्रत्ययः भवति अर्थात् अभिजन शब्दोऽपि अत्र पूर्वोषित देशवाची भवति। अत्र बन्धुभ्यः न भवति। अत्र अतः बन्धुशब्द अत्र अभिजन शब्दः अत्र बन्धुवाचः नास्ति। अपितु पूर्वबन्धुनिवासदेशः अत्र अभिजन शब्दः कथ्यते। निवासः अत्र साम्प्रतं यत्र अस्माकं निवासः वर्तते स देशः अत्र निवासः इत्युच्यते। तो सुगुणः अभिजनः सुगुणः निवासः इत्युक्ते सुगुणः अभिजनः अस्य इति विषये अणप्रत्यये सौगुणः एवं मथुरा शब्दात् माथुरः राष्ट्र शब्दात् घ प्रत्ययात् राष्ट्रियः। निवासाभिजनयोः को विशेषः? अत्र पुनः प्रश्नः आगतः। अत्रापि काशिकाकारः तस्य विषये सम्यक् वदति। यत्र सम्प्रति उष्यते स निवासः यत्र पूर्वैः अर्थात् पूर्वबान्धवैः तत्र उषितं सः अभिजनः। अत्र योग विभागात् वर्तते यत् अभिजन इति शब्दस्य आयुधजीविभ्यश्च इत्यत्र तत्र अनुवृत्तिः स्यात्। एतदर्थम् अत्र पृथक् पृथक् अन्यथा तत्र सोस्य निवासाभिजनौ जनयोः एवं सोस्य निवासाभिजनौ इति तत्र सूत्रं स्यात्। अत्र एतद् विषये यद्यपि भाष्यग्रन्थे बहु व्याख्यानं नास्ति तथापि यत् आवश्यकं तद् व्याख्यानम् अत्र विद्यते एव। अत्र भाष्यकारः कथयति यतोहि उभयोः सूत्रयोः सहैव व्याख्यानं भाष्ये वर्तते। अत्र वस्तुतः अभिजन निवास इति पदयोः विषये एव चिन्तनम् अस्ति भाष्यकारस्य। निवासाभिजनयोः को विशेषः? निवासानां यत्र सम्प्रति उष्यते अभिजनां यत्र पूर्वैः उषितम् इत्युक्तं वर्तते। अत्र कैयटः अपि एतस्य व्याख्यानविषये कथयति। अभिजनशब्देन पूर्वे बान्धाः उच्यन्ते तत्सम्बन्धात् देशः अभिजनः गृह्यते। निवासशब्देन नापि अधिकरणसाधनेन देश एव इत्यभिप्रेत्य अत्र प्रश्नः वर्तते। निवासो नाम यत्र स्वयं वसति स तस्य निवासः यत्र पूर्वबान्धवानाम् उषितं सः अभिजनः। निवाससाहचर्यात् अभिजनः अपि शब्दः अत्र देशवाची भवति न तु पूर्वबान्धुवाची भवति। एवं रूपेण अत्र कैयटः एतस्य व्याख्यानं कृतवान्। नागेशोऽपि एतदेव व्याख्यानं समर्थितवान्। अग्रे सूत्रं वर्तते वासुदेवार्जुनाभ्यां बुन्। एतत् सूत्रस्य विषये अत्र काशिकाकारः कथयति यत् वासुदेव शब्दात् अर्जुन शब्दात् तत्र प्रत्ययः भवति। कस्मिन् अर्थे प्रत्ययः भवति एतस्मिन् विषये अत्र कथयति सोऽस्य भक्तिः इत्येतन् विषये अर्थात् सोऽस्य निवासः इत्यस्मात् सूत्रात् सः अस्य इत्यंशस्य अत्र अनुवृत्तिर्भवति। अथ च भक्ति इत्यस्मात् सूत्रात् भक्ति इत्यर्थस्य अनुवृत्तिर्भवति।
तेन वासुदेवार्जुनाभ्यां गन्ताभ्यां प्रातिपदिकाच्च गुणप्रत्ययः भवति सोऽस्य भक्ति इत्यस्मिन् विषये। एतत् सूत्रम् अत्र पूर्वकथितस्य छ प्रत्ययस्य अण प्रत्ययस्य च अपवादत्वेन बाधनं विधाय प्रवर्तते। तेन वासुदेवः भक्तिरसीति वासुदेवकः, अर्जुनः भक्तिः अस्य इति अर्जुनकः इति भवति। गुण प्रत्यय, गुण इत्यत्र केवलं नकारस्य तत्र संज्ञा लोपो भवतः। अनन्तरं वु इत्यस्य योर्नाको अकादेशे अन्यत् सर्वं तत्र यदा कार्यं भवति तदा वासुदेवकः अर्जुनकः इति रूपं जायते। ननु वासुदेव शब्दात् गोत्रक्षत्रियाख्येभ्यो इति भूय अस्त्येव, न चात्र भूयवियोर्विशेषोऽपि तत् किमर्थं वसुदेव ग्रहणम्? संज्ञैषा देवता विशेषस्य न क्षत्रियाख्य। अत्र प्रश्नः भवति, यतोहि अत्र सूत्रं वर्तते अग्रे गोत्र क्षत्रियाख्येभ्यो बहुलं भूयि। गोत्रवाचिनः ये शब्दाः, क्षत्रियवाचिनः ये शब्दाः, तेभ्यः बहुलतया भूय प्रत्ययः भवति। अत्र वसुदेव शब्दः अपि वासुदेव शब्दोऽपि तत्र क्षत्रियविशेषवाची वर्तते। अतः तस्मादपि अनेनैव सूत्रेण भूय प्रत्यय कृते सति वासुदेवकः इति रूपं स्यात्। न च अत्र स्वरभेदः न च स्वरूपभेदः। यतोहि गुण इति प्रत्यय कृते सत्यपि इनित्यादि सूत्रेण आद्युदात्ता भवति, एवं भूय प्रत्यय कृते सत्यपि इनित्यादि सूत्रेण आद्युदात्तता भवति। स्वरूपमपि तथैव भूय प्रत्यय सत्य वासुदेवकः, गुण प्रत्यय कृते सत्यपि वासुदेवकः। अत्र उभयत्र न कश्चन भेदः। तर्हि किमर्थम् अत्र वासुदेव पदस्य वासुदेवार्जुनाभ्यां गुणिति सूत्रे ग्रहणं वर्तते इति प्रश्नः। एतस्य समाधानम् अत्र वदति ग्रन्थकारः, यत् वासुदेव इति क्षत्रियाख्या संज्ञा नास्ति। एषा संज्ञा देवता विशेषस्य वर्तते। तो देवता विशेषवाचकत्वात् अत्र क्षत्रिय पदेन वासुदेव शब्दस्य ग्रहणं न भवितुमर्हेत्। फलतः अत्र संज्ञावाचकः यः देवता विशेषवाचकः यः वासुदेव शब्दः, तस्मात् वासुदेवकः इति स्वरूपलाभाय अर्थलाभाय च वासुदेवार्जुनाभ्यां गुणिति सूत्रे अत्र वासुदेव पदस्यापि निर्देशः विद्यते। अग्रे तावत् अजाद्यदन्तम् अल्पाजतरम् इति अर्जुन शब्दस्य पूर्वनिपातनम् अकुर्वन् ज्ञाप्यते अभ्यर्हितं पूर्वनिपतितं भवति। अत्र प्रश्नः भवति, वासुदेवस्य अर्जुनश्च इति अर्जुन वासुदेवौ इति स्याताम्, कथं वासुदेवार्जुन इति? यतोहि अजाद्यदन्तं, तत्र अजाद्यदन्तम् अत्र अर्जुन शब्दः वर्तते, अजादि वर्तते, अत्र अदन्तोऽपि वर्तते। तो अजाद्यदन्तस्य पूर्वनिपातः भवति, तेन अर्जुन वासुदेवाभ्याम् इति भवितव्यं। कथं वासुदेवार्जुनाभ्याम् इति सूत्रविषये चिन्तनमस्ति। तद्विषये अत्र कथयति अभ्यर्हितञ्च, अभ्यर्हितस्य पूर्वनिपातः वासुदेवार्जुनयोः अत्र वासुदेव अभ्यर्हितः भवति। समाधे तो अभ्यर्हितः नाम पूजितः, सम्मानितः, अधिकः सम्मानितः इत्यर्थः। यद्यपि सर्वे सम्मानिताः भवन्ति, किन्तु यस्य सम्मानः अधिकः भवति इति कृत्वा अभ्यर्हितपदेन तस्य ग्रहणं क्रियते। अस्मादेतस्य पूर्वनिपातः। एवं विचारः अत्र आशङ्काग्रन्थे एतस्मिन् सूत्रे विहितः वर्तते। भाष्यकारः अत्र विचार्य तथैव किं यः भाष्ये यः विचारः तस्यैव तमेव विचारं गृहीतवान् काशिकाकारः। अतएव मुख्यविचारः तु भाष्यकारी एव। किमर्थं वासुदेव शब्दात् गुण विधीयते, न गोत्रक्षत्रियाख्येभ्यो बहुलं भूयि इत्यनेव सिद्धं। नैयस्ति विशेषः वासुदेव शब्दात् गुणो वा भूयो वा तदेव रूपं स एव स्वरः। तदेव रूपं भी तथैव वर्तते, स्वरूपी तथैव वर्तते। अतः भिन्नता एतस्य पाठस्य का आवश्यकता इति प्रश्नः।
अत्र विषये प्रदीपकारः किञ्चित् वक्ति किमर्थमिति भाष्यप्रतीकमादाय वसुदेवस्य अपत्यं वासुदेवः ऋष्यन्धकीति अण्णन्तः तत्र गुरोतत्र क्षत्रियात्वाच्च भूय रूपसरयोः सिद्धत्वात् प्रश्नः। वसुदेवस्य अपत्यं पुमान् वासुदेवः ऋष्यन्धकीति सूत्रेण अत्र अण् प्रत्ययः वर्तते वासुदेव शब्दे। अतः वासुदेवस्य अपत्यत्वात् गोत्रापत्यम् आदाय अत्र गोत्रवाची अपि भवति। वसुदेवः क्षत्रियः अतः क्षत्रियवाचकत्वं मे भवति। अतः अत्र भूय प्रत्ययः तत्र गोत्रक्षत्रियाख्येभ्यो बहुलम्बु इति सूत्रेण भवितुमर्हति। पुनः किमर्थं प्रश्नः एवं रूपेण एतस्य विचारं कृतवान्। एतस्मिन् विषये नागेशः गोत्र इति विषये स्वकीयम् अरुचिं सूचयति। सः कथयति अपत्याधिकारात् उत्तरत्र लौकिकं गोत्रम् तच्च प्रवराध्याय प्रसिद्धमेव न चैतत् तत्प्रसिद्धम् अतएव अग्रे नैषा क्षत्रियाख्या इत्येव भाष्ये वक्ष्यते। तात्पर्यं किमस्ति? तात्पर्यम् इदं वर्तते यत् गोत्रपदेन तस्यैव ग्रहणं भवति यत्र गोत्र प्रवराध्याय येषां तेन रूपेण तथा विचारः वर्तते। तो अत्र गोत्र प्रवराध्याये वासुदेव इति शब्दस्य पाठः नास्ति। अतः गोत्रत्वेन वासुदेवस्य ग्रहणं न भवितुमर्हति। अपि च वसुदेवस्य अनन्तरापत्यं वासुदेवः इत्युक्ते अत्र पत्यार्थकत्वेन पारिभाषिकस्यापि गोत्रशब्देन तत्र वासुदेव शब्दस्य ग्रहणं न भवितुमर्हति। यतोहि अत्र वासुदेवः अनन्तरापत्यं वर्तते न तु गोत्रापत्यम्। अतः गोत्रत्वेनापि तस्य व्यवहारः न भवितुमर्हति। अतः इदं चिन्त्यं वर्तते कैयटकथनम् अपत्याधिकारात् उत्तरत्र लौकिकं गोत्रं तच्च प्रवराध्याय प्रसिद्धमेव न चैतत् प्रसिद्धम् अतएव अग्रे नैषा क्षत्रियाख्या इत्येव भाष्ये एवं रूपेण कैयट विषये तत्र गोत्र विषये काचन अरुचिः सूचिता नागेशेन। अग्रे तावत् भाष्यकारस्य विषये यः भाष्यकारेण यः प्रश्नः उत्थापितः तद्विषये अत्र भाष्यकारः स्वयमेव समाददाति। एवं इदं तर्हि प्रयोजनं वासुदेव शब्दस्य पूर्वनिपातं वक्ष्यामि। वासुदेवस्य पूर्वनिपातः स्यात् अथवा नैषा क्षत्रियाख्या संज्ञा नैषा क्षत्रियाख्या संज्ञा एषा तत्र भवति। अर्थात् वासुदेवस्य पूर्वनिपातार्थम् एतत् सूत्रं वर्तते न वासुदेवस्य ग्रहणमत्र वर्तते। अर्थात् अव्यवहितम् इत्यनेन तस्य पूर्वनिपातः भवति। किन्तु एतत् समाधानं तत्र विहाय कथम् अथवा इत्यादिना द्वितीयं समाधानमत्र दत्तं भगवता भाष्यकारेण। एतद्विषये कैयटः किञ्चित् चिन्तयति। पूर्वनिपातम् इति अभ्यर्हितं पूर्वं निपतति इत्यस्य अर्थस्य ज्ञापनार्थं। यतो हि अभ्यर्हितं च इति वार्तिकं वा सूत्रं वा किमपि नास्ति। किन्तु वचनं विना वासुदेवार्जुनाभ्याम् इति तत्र प्रयोगः साधु कथं स्यात्? एतदर्थम् अत्र अर्जुनस्य वासुदेवस्य ग्रहणं वर्तते। वासुदेवग्रहण इति सूचयति सूत्रकारः यत् यः अभ्यर्हितः भवति तस्य पूर्वनिपातः क्रियते। वासुदेवस्य पूर्वनिपातं वक्ष्यामि इति विषये। अथवा नैषा क्षत्रियाख्या संज्ञा वासुदेव इति तत्र क्षत्रियवाचिनी काचन संज्ञा नास्ति। नैषा संज्ञा एषा तत्र भवतः भगवतः कृष्णस्य एषा संज्ञा वर्तते, नाम वर्तते। अतः नाम यद् वर्तते तद् गोत्रवाची अथवा तत्र संज्ञावाची न भवति। यतोहि एवं रूपेण अत्र एतस्य ग्रहणम्। अग्रे सूत्रं वर्तते जनपदीनां जनपदवत् सर्वं जनपदेन समानशब्दानां बहुवचने इति सूत्रमस्ति। एतत् सूत्रस्य विषये काशिकाकारः किं वदति पूर्वं काशिका दृष्ट्या वयं जानीमः। अनन्तरं भाष्यकारदृष्ट्या
तत्र विचारः भविष्यति। अत्र काशिकाकारः कथयति जनपदिनो ये बहुवचने जनपदेन समान शब्दः तेषां जनपदवत् सर्वं भवति प्रत्ययः प्रकृतिश्च सोऽस्य भक्ति इत्येतस्मिन् विषये। अर्थात अत्र जनपदिना ये जनपदिना जनपदे ये सन्ति ते जनपदिनः। तो ये जनपदिनः सन्ति ते बहुवचने विषये तद्वाचिनः तत्र जनपदिवाची यः शब्दः वर्तते तेन जनपद शब्दवत् तत्समान शब्दः ते गृह्यन्ते तेन सर्वं भवति इत्यर्थः। तत्र जनपदम् उद्दिश्य यः प्रत्ययते स अत्र जनपदी वाचकाः शब्दात् भवति। प्रकृतिश्च सैव प्रकृत्यादेशः कश्चन कुत्रापि भवति तदपि भवति, किन्तु एतत् सर्वं कदा भवति सोऽस्य भक्तिः इत्यस्मिन् विषये। अत्र जनपद तदबध्योषि इति प्रकरणे ये प्रत्ययाः विहिताः ते जनपदिभ्यः अपि अस्मिन् अर्थे अतिदिश्यन्ते। जनपदी शब्दस्य अर्थः यथा अत्र पूर्वम् आगतं जनपदस्वामिनः क्षत्रियाः जनपदिनः वर्तन्ते। जनपदस्वामिनः क्षत्रियाः जनपदी शब्देन गृह्यन्ते। अङ्गः जनपदः येषां ते अङ्गाः वर्तन्ते। तो अंगा जनपदो भक्ति अस्य इति विग्रहे अंग शब्दात् तत्र भूय पद प्रत्यय कृते सति आंगकः वांगकः सव्यकः पौंड्रकः। तो अत्र भूय प्रत्ययः कृतः वर्तते। तेन भूय प्रत्यय कृते सति एते शब्दाः अत्र सिद्धः भवन्ति। तदवत् यतो अत्र जनपदः भक्ति अस्य इति जनपद शब्दात् भवति। आंगकः वांगकः सव्यकः पौंड्रकः भूय प्रत्ययः भवति। तदवत् अत्र अंग शब्दः यः वर्तते अंगाः क्षत्रियाः अंगदेश निवासने क्षेत्रते अंगाः उच्यन्ते। अंगा क्षत्रियाः भक्तिः अस्य इति आंगकः। वंगाः क्षत्रियाः इति तत्र सह भक्तिः अस्य इति वांगकः एवं सव्यकः पौंड्रकः इति भवति। जनपदे नाम इति किं जनपदिवाचिनः ये शब्दाः ते गृह्यन्ते कथमिति पञ्चालाः ब्राह्मणाः भक्तिः अस्य। पञ्चालदेशीयाः ब्राह्मणाः पाञ्चालाः भवन्ति। तो पञ्चालाः ब्राह्मणाः भक्तिः अस्य अत्र भवति। यतो हि अत्र जनपदवाची शब्दः क्षत्रियाणामेव वाचकः भवति, ब्राह्मणानां वैश्यानां शूद्राणां वाचकः न भवति। अतः तत्र एवं भूतप्रयोगोऽपि न जायते। तर्हि अत्र प्रश्नः भवति जनपदवत् सर्वम् इति सर्वशब्देन कस्य ग्रहणं भवति? सर्वशब्दः अत्र उच्यते सर्वग्रहणं प्रकृत्यतिदेशार्थं प्रकृतेः अतिदेशः स्यात् स च द्वेकयोः प्रयोजयति। अर्थात् द्वित्वविषये एकत्वविषये। वृद्धिनिमित्तेषु भूयादिषु विशेषः नास्ति। वृद्धिनिमित्तेषु भूयादिषु कश्चन विशेषः नास्ति। मद्रवृज्योः कनि विशेषः, किन्तु मद्र शब्दात् वृज शब्द यदा कन प्रत्ययः क्रियते तदा विशेषः भवति। मद्रस्य अपत्यम् इति विग्रहे द्वज मगध कलिंग सूर मसा दण इति सूत्रात् अण प्रत्यय कृते सति माद्रः इति निष्पद्यते। एवं वृज शब्दात् वृद्धेत् कोसलादा जाद् इति सूत्रेण ह्यंग प्रत्यय सति तत्र वृज शब्दात् वार्यः इति भवति। सा भक्ति अस्य इति प्रकृते निर्हासे कृते मद्रकः ब्रजिकः इति रूपं जायते। जनपदेन समान शब्दानाम् इति किम् इत्यस्य किं तात्पर्यम्? तत्र अनुषण्डः जनपदः पौरवः राजः स भक्ति अस्य इति विषये तत्र पौरवीयः इति रूपम् अत्र साधितः वर्तते। एवं बहुवचन ग्रहणं समान शब्दता विषय लक्षणार्थम्। अत्र बहुवचने इति तत्र सूत्रे आगतं वर्तते। बहुवचने इति समान शब्दानां बहुवचने। बहुवचन ग्रहणस्य तात्पर्यं किमस्ति? समान शब्दता विषय लक्षणार्थम् अत्र वर्तते। अन्यथा यत्रैव समान
शब्दता तत्रैव आदेशः स्यात् अन्यत्र न स्यात्। एक वचन द्विवचनयोर न स्यात्। वांगो वांगौ वा भक्ति अस्य अत्र न भवतु परे तत्र वांगाः भक्ति अस्य इति बहुवचने। बहुवचने तु बहुवचने समान शब्दानाम् एक द्विवचनयोः सत्यपि शब्दभेदे अतिदेशः भवति। शब्दभेदेपि अतिदेशः भवति। वांगः इति प्रयोगः भवति, वांगी इति प्रयोगः भवति, वांगकः इति प्रयोगः भवति। तो वांगः वांगी व भक्ति अस्य इति वांगकः इति रूपस्य सूत्रे जायते। एवं रूपेण काशिका ग्रन्थे एतस्य सूत्रविषये व्याख्यानमत्र जातं। भाष्यकारः अपि अत्र सम्यक्तया एतस्य सूत्रस्य व्याख्यानं विददाति। स कथयति अत्र सूत्रे सर्वग्रहणस्य प्रयोजनं किमस्ति, किमर्थम् अत्र सर्वग्रहणं वर्तते। अत्र कैयटः अपि किञ्चित् भक्ति जनपदिनः इति प्रयोगमादाय भाष्य तत्र सूत्रघटकं जनपदिनः। यद्यपि जनपदिनः इति प्रयोगः नास्ति, अत्र जनपदिनां जनपदवत् सर्वं जनपदेन समानशब्दानां बहुवचने। तो अत्र जनपदिन् इति शब्दस्य व्याख्यानं विदधाति। जनपदिनां इति शब्दस्य नहीं, जनपदिन् इति शब्दस्य व्याख्यानं। जनपदिना जनपदस्वामिनः क्षत्रियाः तद्वाचिनां बहुवचने जनपादिवाचिना शब्देन समानश्रुतीनां जनपदवत् सर्वं भवति। अर्थात् स्वस्वभक्ति इत्येषन् विषये यथा अंगाः जनपदः भक्ति अस्य इति अंगकः अवृद्धादपि यत्र भूय प्रत्ययः भवति एवं अंगाः क्षत्रियाः भक्ति अस्य इति विषये अत्र तथा करणं भवति। एवं स्थिते इति प्रश्नः सर्ववचनम् इति वर्तते। सर्ववचनं तो सर्ववचनं अंतरेणापि सर्व इति शब्दः वर्तते। सर्ववचनं किमर्थं तत् सर्वशब्द इति विषये यतोहि तत्र सर्वशब्दः सर्ववचन शब्दः सुनाति। सर्ववचनं किमर्थम् अर्थात् सर्वशब्दस्य कथनं किमर्थम् इति तात्पर्यं वर्तते। तो अंतरेणापि सर्ववचनं जनपदवति इति सामान्य आदेशः अत्र क्रियमाणः सर्वस्य भविष्यति इति भावः इति तात्पर्यम्। सर्ववचनं किमर्थमिति विषये भाष्यकारः तस्य प्रश्नस्य अत्र समाधानं प्रस्तौति। सर्ववचनं प्रकृतिनिर्हासार्थम् इत्युक्तं। किं तात्पर्यम् अत्र स्यात्? सर्ववचनं क्रियते प्रकृतिनिर्हासार्थम्। प्रकृतिनिर्हासो यथा स्यात्। निर्हासानाम् अपचयः अल्पत्वं। तो प्रकृतेः अल्पत्व विधानाय तथा कृतं वर्तते। असति सर्वग्रहणे प्रत्ययस्यैव प्राधान्यात् तद्देशः स्यात् न तु प्रकृतेः अपि स्यात्। सर्वग्रहणात् तु प्रकृतेः अपि भवति, तस्यापि अपचयः स्यात्। निर्हासः अपचयः जनपदाधिकार विहित प्रत्यय प्रकृति तुल्यता इति एतस्य मुख्यं तात्पर्यम् आयाति। एवं च तस्य अपचयः फलति। तच्च मद्रवृद्ध्यर्थम् वृद्ध्यर्थं द्रष्टव्यम्। अर्थात् वृद्धिसंज्ञा वृद्धिनिमित्तेषु भूयादिषु विशेषभावम् अत्र तच्च इति। तच्च अर्थात् द्वित्वैकत्वयोः शब्दभेदातिदेशः प्रकृतिनिर्हासार्थः न तु बाहुत्ये वर्तते। तत्र मद्रा इति शब्दभेदाभावात् मद्रकादि विषये एवं रूपेण अत्र चिन्तनमस्ति। अग्रे तावत् उच्यते अत्रैव माद्रः भक्तिः अस्य इति माद्रौ वा। माद्रः भक्तिः अस्य माद्रौ वा भक्तिः अस्य इति विषये तत्र एकवचनान्तः विग्रहः भवेन्नाम द्विवचनान्तेन विग्रहः भवेन्नाम तत्र भद्रकः इत्येव रूपो भवति। वार्यः भक्ति अस्य वार्यौ वा भक्तिः अस्य इति वृजिक इत्येव भवति। तत्र भूय प्रत्ययः कथम् अत्र वृजिक इत्येव भवति।
तत्र वृद्धेत् कौशलित्रेण अत्र वर्तते। अत्रापि वार्यः भक्ति अस्य वार्यो भक्ति अस्य इति विषये वृजिक इति वृजिक इत्युक्ते अत्र वृजिक इति तस्य आदेशादिकं भवति, तेन अस्य एतस्य स्वरूपं तादृशं स्वरूपं सिद्ध्यति। एवं रूपेण एतस्यापि सूत्रस्य विषये विचारः सञ्जातः। अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।